न तदस्ति न तदस्ति न तदस्ति पृथिव्यां वा पृथिव्यां वा पृथिव्यां वा दिवि देवेषु दिवि देवेषु दिवि देवेषु वा पुनः वा पुनः सत्त्वं प्रकृति सत्त्वं प्रकृति सत्त्वं प्रकृति जैर्मुक्तं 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 यदेभिः यदेभिः स्यात् त्रिभिर्गुणैः स्यात्त्रिभिर्युगैः न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः No one neither here nor among the celestials in the higher planetary system is free from these states of material nature. ब्राह्मण क्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः Brahmana, Kshatriya, Vaishya, and Shudra are divided in Devak. They do based on their nature. Parantapa, शमोदम Shamodama, तपःशौचं Tapashaucham, शान्तिरार्ज Shantiraja, वमेव च Vameva cha, ज्ञानं विज्ञानं Jnanam Vijnanam, आस्तिक्यम् Astikyam, ब्रह्मकर्म Brahmakarma, स्वभावजं Swabhavajam, शमोदमस्तपःशौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम् The nature of Brahmanas is characterized by their calmness, discipline, austerity, tolerance, honesty, knowledge, wisdom, and belief in God. शौर्यं तेजो Shauriyam tejo, धृतिर्दाक्ष्यं Dhritirdakshyam, युद्धे चाप्य Yuddhe chapya, पलायनं Palayanam, दानमीश्वर Dhanamishwara, भावश्च Bhavascha, क्षात्रं कर्म Kshatram karma, स्वभावजं Swabhavajam, शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् Kshatriyas are characterized by their qualities of heroism, vigor, fairness, dexterity, steadfastness in battle, leadership and generosity. कृषिगौ रक्ष्य Krishigau rakshya,
कृषिकौ रक्ष्य वाणिज्यम् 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 वैश्यकर्म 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 स्वभावजम् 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 परिचर्या परिचर्यात् परिचर्यात्मकं कर्म मकं कर्म मकं कर्म शूद्रस्यापि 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 स्वभावजम् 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 कृषिकौ रक्ष्य वाणिज्यम् वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् Those who are good at cultivation, cattle rearing and trade are known as Vaishyas. Those who are very good in service are classed as Shudras. स्वे स्वे कर्म स्वे स्वे कर्म स्वे स्वे कर्म न्यभिरतः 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 संसिद्धिं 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 लभते नरः लभते नरः लभते नरः स्वकर्म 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 निरतः सिद्धिं निरतः सिद्धिं निरतः सिद्धिं यथा विन्दति यथा विन्दति यथा विन्दति तच्छृणु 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 स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु One can attain the highest perfection by devotion to one's natural work. Listen to me how one attains perfection while engaged in one's natural work. यतः प्रवृत्ति यतः प्रवृत्ति यतः प्रवृत्ति भूतानां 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 येन सर्वं येन सर्वं इदं ततम् इदं ततम् इदं ततं स्वकर्मणा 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 तमभ्यर्च्य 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 सिद्धिं विन्दति सिद्धिं विन्दति सिद्धिं विन्दति मानवः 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 यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः One attains perfection by worshipping the Supreme Being from whom all beings originate and by whom all this universe is pervaded through performance of one's natural duty for him. श्रेयान् स्वधर्मो श्रेयान् स्वधर्मो श्रेयान् स्वधर्मो विगुणः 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 परधर्मात् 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 स्वनुष्ठितात् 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 स्वभाव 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 नियतं कर्म नियतं कर्म नियतं कर्म कुर्वन्नाप्नोति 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 किल्बिषम् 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 श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् It is better to engage in one's rightful conduct, even though one may not perform it to perfection, rather than to accept another's conduct to perform it perfectly. Responsibility prescribed according to one's nature are never offered by sinful reactions. सहजं कर्म सहजं कर्म सहजं
सहजं कर्म कौन्तेय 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 सदोषमपि सदोषमपि न त्यजेत् न त्यजेत् सर्वारम्भा सर्वारम्भा हि दोषेण विदोषेण धूमेनाग्निरि धूमेनाग्निरि वावृताः मावृताः सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः Even work has some defect. Just as fire is covered by smoke, one should not give up the work that is born of his own nature, even if such work is full of fault, O Kaunteya. असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासे नाधिगच्छति असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छति One whose intelligence is always free from selfish attachment, who has controlled the mind and who is free from desires, by practicing renunciation, attains the ultimate state of perfection of self-work and actionlessness. सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा Understand from me how one has achieved this perfection and can attain the supreme state of truth Brahman by acting in the way I shall now summarize. Kaunteya. बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ
रागद्वेषौ व्युदस्य च बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ युधस्य च Endowing with purified intellect, subduing the mind, with firm resolve turning away from the objects of sense, giving up all likes and dislikes. विविक्तसेवी लग्वाशी लघ्वाशी यतवाक्ता यतवाक्का यमानसः यमानसः ध्यानयोग परो नित्यम् परो नित्यम् वैराग्यम् समुपाश्रितः विविक्तसेवी लग्वाशी यतवाक्काय मानसः ध्यानयोगपरो नित्यम् वैराग्यं समुपाश्रितः